उपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकरिणे वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलम् लम्बोधराय चन्दाय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलं पञ्चहस्ताय वन्द्याय पाशाम्बुषभराय च श्रीमदे गजगन्माय श्रीगणेशाय मङ्गलं द्वै बालाय हेरम्भाय महात्मने निकडाय खुवाहाय श्रीगणेशाय मङ्गलम् कृष्णशृङ्गाय याचिताय क्षिप्राभेष्टात् तदायिनि सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्बि यज्ञसोदाय सर्वविघ्ननिवारिणि दुर्वादलसुपूजाय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय मङ्गलम् सिन्दूरारम्यवर्णाय नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं विघ्नहर्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायै कदन्दाय श्रीगणेशाय मङ्गलं समस्तगणनाथाय विष्णुवेदुमगे ददे त्रयक्षाय फलच्चन्द्राय श्रीगणेशाय मङ्गलम् चतुर्षीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय पूजाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणि ण्ठण्ठरूपाय श्रीगणेशाय मङ्गलं कष्टाहर्ते द्विवेहाय भक्तिष्ठ विनायकाय विभवे श्रीगणेशाय मङ्गलम् चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलं श्रीचामुण्डा प्रसन्नवर्धनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलं श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलं श्रीकण्ठप्रेमपुत्राय गविमगवासि द्वान्त्रिशं रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकरिणे वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलम् लम्बोधराय चन्दाय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलं पञ्चहस्ताय वन्द्याय पाशाम्बुशधराय च श्रीमद् चाय मङ्गलं द्वै मातुराय बालाय हेरम्बाय महात्मने निकटाय गुवाहाय श्रीगणेशाय मङ्गलं कृष्णशृङ्गाय याचिताय क्षिप्राविष्टात्लायिनि सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्बि यज्ञसोदाय सर्वविज्ञनिवारिणि दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय मङ्गलं नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं विघ्नहर्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय कदन्वाय श्रीगणेशाय मङ्गलं समस्तगणनाधाय विष्णुवेदुमघे दवे त्रयक्षाय फलचन्द्राय श्रीगणेशाय मङ्गळं चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने भक्ततुण्ठाय कूर्जाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणि उद्धण्ठधण्ठरूपाय श्रीगणेशाय मङ्गलं कष्टाहर्ते द्विदेहाय भक्तेष्ट जयदायिनी विनायकाय विभवे श्रीगणेशाय मङ्गलं सच्चिदानन्दरूपाय निर्गुण गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डा प्रसन्नवर्धनाय च श्री कण्ठप्रेमपुत्राय गविमगवासि द्वां रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय द्वन्द्वमोददा वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय पञ्चहस्त य वन्द्याय पाशाम्बुषभराय च श्रीमदेगजगन्माय श्रीगणेशाय मङ्गलं वै बालाय हेरम्माय महात्मने निकडाय खुवाहा कृष्णशिंगाय याचिताय क्षिप्राविष्टातलायिनि सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्बि यज्ञसोदाय दुर्वादलसुपूजाय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय मङ्गलम् सिन्दूरारम्यवर्णाय नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं विघ्नहर्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायै कदन्दाय श्रीगणेशाय मङ्गलं समस्तगणनाथाय विष्णुवेदूमगे ददे त्रयक्षाय फलच्चन्द्राय श्रीगणेशाय मङ्गलम् चतुर्षीयाय मान्याय सर्वविद्याप्रदायिने वक्त्रतुण्डाय पूजाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणे उद्दण्ठरूपाय श्रीगणेशाय मङ्गलं कष्टाहर्ते द्विदेहाय भक्तेष्ट जयदायिनि विनायकाय विभवे श्रीगणेशाय मङ्गलम् स्य चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलं श्रीचामुण्डा सुपुत्राय प्रसन्नवर्धनाय च श्री जराजसेव्याय श्रीगणेशाय मम